ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुय्यमानोऽप्यगुणो विभुर्विजयतेतराम् पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्वरप्रकरणं पठन्तः स्मः। अत्रापि समासस्वरप्रकरणम् अस्माभिः पठ्यमानं वर्तते। गतपाठे अस्माभिः सर्वादौ अत्र सूत्रं पठितं क्षेपे। समासस्वरप्रकरणस्यास्य अस्माकं क्रमे गतपाठः षोडशः पाठः प्रवृत्तः। तत्र क्षेपे इति अस्माभिः सर्वादौ सूत्रं पठितम्। उदराश्वेषुषु पूर्वम् अन्तोदात्तं बहुव्रीहौ निन्दायाम् इति अस्य सूत्रस्य अर्थः दृष्टः। घटोदरः, कटुकाश्वः, चलाचलेषु इति तत्र इमानि उदाहरणानि दृष्टानि। अनुदरः इत्यत्र नैसुभ्याम् इति भवति विप्रतिषेधेन इति उक्तम्। ततः नदीबन्धुनि इति अग्रिमं सूत्रम् अस्माभिः पठितं। बन्धुशब्दे परे नद्यन्तं पूर्वम् अन्तोदात्तं बहुव्रीहौ। गार्गीबन्धुः इति उदाहरणं पठितं। नदी किं ब्रह्मबन्धुः, ब्रह्मशब्दः आद्युदात्तः, बन्धुनि किं गार्गीप्रियः इति च तत्र प्रत्युदाहरणं दृष्टं। ततः निष्ठोपसर्गपूर्वमन्यतरस्याम् इति अग्रिमं सूत्रं पठितं। निष्ठान्तं पूर्वपदम् अन्तोदात्तं वा प्रधौतपादः इति उदाहरणं दृष्टं। ततः निष्ठा किं प्रसेचकमुखः, उपसर्गपूर्वकं किं शुष्कमुखः, इमानि च प्रत्युदाहरणानि दृष्टानि। ततः तत्र अग्रिमं सूत्रं पठितम् उत्तरपदादिः। उत्तरपदाधिकारः आपादान्तम्, आद्याधिकारस्तु प्रकृत्या भगालम् इत्यवधिकः आद्यधिकारस्तु। ततः कर्णो वर्णलक्षणात् इति अग्रिमं सूत्रं पठितं। वर्णवाचिनः लक्षणवाचिनश्च परः कर्णशब्दः आद्युदात्तः बहुव्रीहौ इति अर्थः दृष्टः। ततः शुक्लकर्णः, शङ्कुकर्णः इति उदाहरणद्वयं पठितं। कर्णः किं श्वेतपादः, वर्णलक्षणात् किं शोभनकर्णः इति इमानि च उदाहरणानि तत्र दृष्टानि, प्रत्युदाहरणानि दृष्टानि। ततः संज्ञौपम्ययोश्च इति अग्रिमं सूत्रं पठितं। तत्र संज्ञौपम्ययोः गम्यमानयोः तत्र यः बहुव्रीहिः तत्र करणशब्दः उत्तरपदमाद्युदात्तं स्यात्। करणशब्दस्वरूपम् उत्तरपदम् आद्युदात्तं भवति इति सूत्रस्य अर्थः ज्ञातः। तत्र मणिकर्णः, औपम्ये गोकर्णः इति उदाहरणं दृष्टं। ततः कण्ठपृष्ठग्रीवाजङ्घञ्च इति तत्र सूत्रान्तरं पठितं। कण्ठादीन्युत्तरपदानि संज्ञौपम्ययोः आद्युदात्तानि स्युर्बहुव्रीहौ इति सूत्रस्य अर्थः दृष्टः। शितिकण्ठः, काण्डपृष्ठः, सुग्रीवः, नाडीजङ्घः इमानि उदाहरणानि दृष्टानि। ततः औपम्ये खरकण्ठः, गोपृष्ठः, अश्वग्रीवः, गोजङ्घः इमानि औपम्ये च उदाहरणानि दृष्टानि। ततः शृङ्गमवस्थायाञ्च इति अग्रिमं सूत्रं पठितं। शृङ्गशब्दः अवस्थायां संज्ञौपम्ययोश्चाद्युदात्तौ बहुव्रीहौ इति सूत्रस्य अर्थः दृष्टः। उदगतशृङ्गः, द्यङ्गुलशृङ्गः,
अत्र शृङ्गोद्गमनाधिकृतः गवादेर्वयोविशेषः अवस्था नाम का इति तदपि परिचायितं। ततः संज्ञायां ऋष्यशृङ्गः, उपमायां मेषशृङ्गः अवस्थेति किं स्थूलशृङ्गः। ततः नयोजरमरं मित्रमृताः इति सूत्रं पठितं। नयः पराः एते आद्युदात्ताः बहुव्रीहौ इति सूत्रस्य अर्थः दृष्टः। ताते जराद्यजरम् अमरम् अमित्रम् अर्दय श्रवो देवेष्वममृतं नयः किं ब्राह्मणमित्रः जेति किं तत्र अशत्रुः। ततः अग्रिमं सूत्रं पठितं पठ्यमानं च अस्ति। सोर्मनसि अलोमोषसि इति। सोः परं लोमोषसि वर्जयित्वा मन्नन्तम् असन्तं च आद्युदात्तं स्यात्। सम्यक्। लोमन् उषस् एतत् शब्दं विहाय एवं खलु नैसोभ्याम् इत्यस्यापवादः। तर्हि अन्नन्तस्य उदाहरणं दृष्टं। तत्र मन्नन्तस्य उदाहरणं दृष्टं। सुकर्माणः सुयुजः अत्र उत्तरपदस्य आद्युदात्तता दृष्टा। स नो वक्षदनिमानः सुब्रह्मा इति एतद् मन्नन्तस्यैव उदाहरणान्तरं दृष्टं। सुब्रह्मा सुब्रह्मन् इति भवति खलु। इमानि उदाहरणानि दृष्टानि। इतः अग्रे एतत् सूत्रगतः विचारः कर्तव्यः वर्तते। उदाहरणान्तराणि अपि द्रष्टव्यानि वर्तन्ते। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। जेति किमिति, जरमरमित्रमृतग्रहणं किमर्थमित्यर्थः, अशत्रुरिति, नैसुभ्याम् इत्युत्तरपदान्तोदात्तत्वं, सोर्मन मञ्च अस्च मनसि, सुकर्माण इत्यादि। यद्यपि आद्युदात्तं द्युचश्छन्दसि इत्यनेन सिद्धमिदं, तथापि सुप्रथिमेत्यादि बह्वजर्थम् अच्छन्दोऽर्थञ्च सूत्रमिति बोध्यं। सुप्रथिमेत्यत्र पृथोर्भावः इति पृथ्वादिभ्य इमनि च रऋतो हलादेर्लघोः इति रादेशः इति एतावत्पर्यन्तः व्याख्याभागः च गते पाठे अस्माभिः पठितः। अयम् अस्माकं क्रमे षोडशः पाठः समासस्वरप्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे समासस्वरप्रकरणस्यास्य सप्तदशः पाठः आरब्धः भवति। तत्र अग्रे नाम सोर्मनसि अलोमोषसि इत्येतस्य सूत्रस्य अग्रिमम् उदाहरणं द्रष्टव्यं वर्तते। सुवर्चाः सुपेशसस्करति। अत्र स्वरविचारः सुवर्चाः इत्यत्र वर्तते। यतः प्रकृते वस्तुतः उदाहरणं तु इत्थं भवति समग्रं। शिवा पशुभ्यः सुमनाः सुवर्चाः सुपेशसस्करति। अत्र सुमनाः सुमनस् एवं खलु इत्यत्रापि विचारः भवितुमर्हति। सुवर्चाः सुवर्चस्, यतः सोर्मन् अस् एवं खलु, एवम् उक्तं खलु। मन् अस् असन्तत्वम् अस्ति एव खलु। सोर्मनसि अलोमोषसि एवं खलु। अतः असन्तत्वात् उभयत्रापि अत्र स्वरविचारः कर्तुं शक्यः। बहुव्रीहिसमासः शोभनं मनः यस्य
शोभनं वर्चः यस्य, एवं खलु। अपि च प्रकृतसूत्रेण सोर्मनसि अलोमोषसि इत्यनेन उत्तरपदस्य आद्युदात्तता भवति। मनाः इत्यत्र सुमना इत्यत्र म इत्यत्र यः अकारः, सुवर्चा इत्यत्र व इत्यत्र च यः अकारः, सः अत्र नाम उदात्ततां प्राप्नोति। ततः अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः, ततः उदात्तादनुदात्तस्य स्वरितः इति स्वरविधानम्। एवं खलु। सुवर्चाः वस्तुतः मम ग्रन्थे सुवर्चाः सुपेशसस्करति इति तत्र वाक्यत्वेनैव लिखितमस्ति। वस्तुतः सुपेशसस्करति इति तत्र ग्रन्थान्तरेषु पृथक् दृश्यते, उदाहरणमेव। तथा चेत् सुपेशसः इति भवति। सु अर्थात् शोभनं, पेशः यस्मिन्, सः सुपेशाः सुपेशसौ इत्येवं रूपाणि भवन्ति। सुपेशस् इति असन्तत्वं भजते। अतः सोर्मनसि अलोमोषसि इत्यनेन उत्तरपदस्य आदिः स्वरः उदात्तः भवति। पकारात् परतः विद्यमानः एकारः उदात्तः भवति। ततः शेषनिघातः, अनुदात्तं पदमेकवर्जम्, अपि च उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरविधानं च अवगन्तव्यम्। सम्यक्। अग्रे कथयति सोः किं कृतकर्म, एवं खलु। कृतं कर्म येन इति बहुव्रीहिः। अत्र मन्नन्तत्वं वर्तते, तथापि प्रकृतसूत्रेण उत्तरपदाद्युदात्तता अत्र न भवति, अपि तु समासस्य इति अन्तोदात्तता नैव, पूर्वपदप्रकृतिस्वरः एव भवति। सम्यक्। यतः बहुव्रीहौ प्रकृत्या पूर्वपदम् इत्यपि अस्ति खलु। ततः मनसि किं सुराजा, एवं खलु। मन्नन्तता अथवा मन्नन्तता अथवा असन्तता अपेक्षिता भवति। सुराजा इत्यत्र तु प्रातिपदिकं सुराजन् इति वर्तते। सम्यक्। अतः अत्र तु मन्नन्तता नास्ति, असन्तता अपि नास्ति इति कृत्वा सु इत्यस्मात् परतः राजन् इत्येतस्य पूर्वपदप्रकृतिस्वरः न भवति। एवं खलु। तर्हि प्रकृते अपि तदेव बहुव्रीह्या यदि विगृह्यते शोभनः राजा यस्य इति, तर्हि पूर्वपदप्रकृतिस्वरः एव अवगन्तव्यः, न तु उत्तरपदादिस्वरः इति भावः। अलोमोषसि किं सुलोम सूषाः। सम्यक्। अत्र सु इति पूर्वपदत्वेन अस्ति, अपि च ततः परतः लोमन् इति अन्नन्तता अपि वर्तते। एवमेव सु इति पूर्वपदात् परतः उषस् इति शब्दः असन्तः सूषाः इत्यत्रापि वर्तते। परन्तु तत्र अलोमोषसि इति निषेधकारणात् प्रकृते उत्तरपदादिस्वरः न भवति, परन्तु पूर्वपदप्रकृतिस्वरः एव अत्र अवगन्तव्यः भवति। शोभनानि लोमानि यस्य, एवं शोभनम् उषः यस्य, एवम् उभयत्र विग्रहः कर्तुं शक्यः। एवं खलु। सुराजा इत्यत्र व्याख्याता किमपि कथयति। राजशब्दः कनिन्युवृषि इति कनिन् प्रत्ययान्तः, लुनातेर्मनिन् लोम, उषदाहे मिथुने सीरिति वर्तमाने उषः कित् उषः, नाम तत्र स्वरव्यवस्थां कथयन् अस्ति। व्यवस्था सम्बद्धा प्रत्ययव्यवस्थां च कथयन् अस्ति इति भावः। अग्रे कपित्विति, कपि तु परत्वात् कपिपूर्वम् इति भवति। एवं खलु। सुकर्मकः सुश्रोतकः। कपिपूर्वमिति किं कथयति। सुभ्यां कपिपरतः पूर्वम् अन्तोदात्तं भवति।
इदं सूत्रमग्रे पठिष्यते ब्रह्मबन्धुकः सुकुमारीकः इत्येवं रीत्या अत्र दत्तं किं सुकर्मकः सुश्रोतकः पूर्वम् उदात्तं भवति समासस्य पूर्वपदम् उदात्तं कपिपरे इति अग्रे पठिष्यते व्याख्याता कथयति कपित्विति अस्यावकाशः सुकर्म अस्य नाम पूर्वं वर्तमाने पठ्यमानस्य सूत्रस्य कपिपूर्वम् इत्यस्यावकाशः अपवरकः एवं स्थिते विप्रतिषेधः तुल्यबलविरोधे सति परत्वात् सुकर्मकः सुश्रोतकः व्याख्यायां च उक्तः अपवरकः इत्यादिषु तत्र कपिपूर्वम् इत्येव प्रवर्तते इति भावः एवं खलु इति अस्ति अत्र विशेषः अग्रिमं सूत्रमधुना पठामः अग्रे सूत्रं भवति क्रत्वादयश्च इति क्रत्वादयः इति प्रथमाविभक्तेः बहुवचनान्तं भवति च इति अव्ययपदं भवति तत्र सोर्मनसि अलोमोषसि इत्यतः सोः इति अनुवर्तते बहुव्रीहौ विश्वं संज्ञायाम् इत्यतः बहुव्रीहौ इत्यनुवर्तते उत्तरपदादिः इति अधिकारः अस्त्येव आदिर्दात्तः इत्यतः उदात्तः इति च अनुवर्तते एवं खलु मूले सूत्रार्थः उच्यते सोः परे आद्युदात्ताः स्युः के क्रत्वादयः नाम क्रतुः आदिः येषान्ते क्रत्वादयः तत्र क्रत्वादिगणे केचन शब्दाः ये सन्ति ते अपि द्रष्टव्याः अत्र क्रतु दृशीक प्रतीक प्रपूर्ति हव्य भव्य भग एते शब्दाः अस्मिन् गणे भवन्ति ततः उदाहरणानि पश्यामः साम्राज्याय सुक्रतुः तर्हि प्रकृते शोभनं क्रतुः यस्य इत्येवं विग्रहे सति प्रकृतसूत्रेण कृत्वादयश्च इत्यनेन क्रतुशब्दः यः अस्ति सः इत्येतस्मात् परतः वर्तते तस्य आद्युदात्तः भवति क्र इत्यत्र विद्यमानः अकारः उदात्तः ततः अनुदात्तं पदमेकवर्जमिति शेषनिघातः उदात्तादनुदात्तस्य स्वरितः इति स्वरितविधानं च अवगन्तव्यम् तदनन्तरं सुप्रतीकः सुहव्यः ततश्च सुप्रतूर्तिम् अनेहसं नाम इमानि उदाहरणानि भवन्ति एतेन गणपाठे शब्दाः अपि अत्र उक्ताः अभूवन् सुप्रतीक इत्यत्र प्रतीक इति शब्दः क्रत्वादिगणे पठितः सुहव्य इत्यत्र हव्य इति शब्दः क्रत्वादिगणे पठितः सुप्रतूर्ति इत्यत्र प्रतूर्ति इति शब्दः गणपाठे पठितः अतः सर्वत्रापि प्रकृते सु इत्येतस्मात् परतः यः वर्णः यः शब्दसङ्घातविशेषः वर्तते यथा सुप्रतीक इत्यत्र प्र सुहव्य इत्यत्र ह सुप्रतूर्तिमित्यत्र प्र एतेषाम् अत्र विद्यमानानाम् अचाम् उदात्तः भवति ततः तत्र नाम अनुदात्तं पदमेकवर्जमित्यनेन शेषनिघातः भवति उदात्तादनुदात्तस्य स्वरितः इति स्वरितविधानं च भवति सम्यक् इति एतावान् विशेषः अस्मिन् सूत्रे भवति अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति आद्युदात्तं मूले सूत्रं पश्यामश्चेत् सूत्रं भवति एवम् आद्युदात्तं द्व्यच्छन्दसि इति आद्युदात्तम् इति प्रथमाविभक्तेः एकवचनान्तं भवति द्व्यच् इति अपि प्रथमाविभक्तेः एकवचनान्तमेव भवति छन्दसि इति तु सप्तमीविभक्तेः एकवचनान्तं भवति ततः सोर्मनसि अलोमोषसि इत्यतः सोः इत्यनुवर्तते उत्तरपदस्य इति च अधिकारः अत्र सम्बध्यते ततः
नाम उत्तरपदादिः एवम् उत्तरपदादिः इति अधिकारः अत्र सम्पद्यते। बहुव्रीहौ विश्वं संज्ञायाम् इत्यतः बहुव्रीहौ इति लभ्यते। आदुदात्तः इत्यतः उदात्तः इति च सम्पद्यते। सूत्रस्य अर्थः द्रष्टव्यः। मूलं पश्यामश्चेत् यदाद्युदात्तं यत् आद्युदात्तं द्व्यच् तत् सोरुत्तरं तद्यदि सोः परतः भवेत् उत्तरं बहुव्रीहौ आद्युदात्तम् इति। बहुव्रीहौ तादृशं पदं यद् आद्युदात्तं भवेत् अपि च सु इत्येतस्मात् परतः भवति तदा तस्य आद्युदात्तता एव भवति इति भावः। एवं खलु। नाम तदेव प्रकारान्तरेण कोऽपि अन्यः स्वरः यदि प्राप्तः भवति समासान्तस्वरो वा सः न भवति। एवं खलु। व्याख्याता किं कथयति इति पश्यामः। नैषुभ्याम् इत्यस्यापवादः ततः अग्रे मूले किं कथयति अधा स्वश्वाः इति अस्ति। शोभनः अश्वाः येषाम् इति विग्रहः अत्र द्रष्टव्यः। सुरथा आथिग्वे सुरथा इत्यत्र विचारः अस्ति। शोभनः रथः यस्य शोभनः अश्वः एवं शोभनः अश्वः येषां ते स्वश्वाः शोभनः रथः येषां सः सुरथा। सम्यक्। व्याख्याता कथयति अशुप्रूषि लटिक् कणिखटि इति क्वन्नन्तः अश्वशब्दः एवं खलु क्वन् इति वर्तते। क्वन् प्रत्ययान्तः अश्वशब्दः नित्। हनिकुशिनीरमिकाशिभ्यः क्थन् इति क्थन्नन्तः रथशब्दः रथशब्दस्तमाः नित् स्वरेणेति मूले उक्तं खलु। नित्स्वरेण अश्वरथौ आद्युदात्तौ इति। अश्वशब्दः अपि च रथशब्दः आद्युदात्तभूतः अस्ति एव। एवं खलु। अतः प्रकृते नाम बहुव्रीहिः अपि अस्ति एव। बहुव्रीहिः परतया विग्रहोऽपि अस्माभिः दृष्टः। अतः उत्तरपदाद्युदात्तता प्रकृते भवति। यद्यपि सः उदात्तः एव तथापि नाम तत्र उत्तरपदाद्युदात्तता एव विधीयते। सम्यक्। स्वश्वा इत्यत्र तदेव नाम यण सन्धिः क्रियते खलु। सु इत्यत्र उकारस्य वकारः भवति। तत्र विद्यमानः यः अ अस्ति सः अश्व इत्येतस्य वर्तते। तस्य आद्युदात्तता भवति। प्रकृतसूत्रेणापि आद्युदात्ततैव भवति। शेषनिघातः भवति। ततः नाम अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः भवति। ततः उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानं च अवगन्तव्यं भवति। सुरथा इत्यत्रापि तथैव रेफात् परतः विद्यमानः यः अकारः सः उदात्तः भवति। ततः अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः भवति। ततः तत्र नाम उदात्तादनुदात्तस्य स्वरितः इति व्यवस्था तत्रापि अवगन्तव्या भवति। सम्यक्। आद्युदात्तं किं या सुबाहुः इत्यस्ति। व्याख्याता कथयति सुबाहुरिति अर्जिदृशि कम्यमि पशिबाध इति प्रत्ययस्वरेण अन्तोदात्तः। अयं शब्दः बहुव्रीहौ अन्तोदात्तः वर्तते। कः बाहुशब्दः आद्युदात्तः नास्ति। आद्युदात्तः नास्ति इति कृत्वा प्रकृतसूत्रेण अनुदात्तं द्व्यच्छन्दसि इत्यनेन उत्तरपदस्य आद्युदात्तता न भवति। परन्तु प्रकृते नैव पूर्वपदप्रकृतिस्वरः अवगन्तव्यः। बहुव्रीहौ प्रकृत्या पूर्वपदम् इति अहं चिन्तयामि। अस्तु। अन्यः अपवादः कोऽपि द्रष्टव्यः। द्व्यच् किं सुगरसत् सुहिरण्यः। सुहिरण्य इत्यत्र विचारः वर्तते। तत्र मूले उक्तं खलु हिरण्यशब्दस्त्र्यच्
व्याख्याता कथयति हन्यतेः कन्यन् हिरच इति कन्यन्तः कन्यन् इति प्रत्ययान्तः अयं शब्दः भवति। हिरण्यशब्दः आद्युदात्तस्त्रयच् नाम आद्युदात्तः एव अस्ति अयं नित्यादरनित्यम् इत्यनेन आद्युदात्तता भवति, तथापि त्र्यच् वर्तते, द्व्यच्कः अयं शब्दः नास्ति इति भावः। सम्यक्। अतः प्रकृते नाम उत्तरपदाद्युदात्तता न भवति, अपि तु यथा यथम् अत्र बहुव्रीहौ प्रकृत्या पूर्वपदम् इत्येतस्य अवसरः अस्ति चेत् तस्य प्रवृत्तिः भवति, पूर्वपदप्रवृत्तिस्वरः भवति इति द्रष्टव्यम्। इति एतावान् विशेषः अनुदात्तं द्व्यच्छन्दसि इत्येतस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना पठामः। व्याख्याता अग्रिमं सूत्रं प्रति इङ्गितं करोति। वीरवीर्यौ मूले सूत्रं पश्यामश्चेत् वीरवीर्यौ च इति भवति सूत्रं। तत्र वीरवीर्यौ इति प्रथमाविभक्तेः द्विवचनान्तं पदं भवति, च इति अव्ययपदं भवति। तत्र वीरश्च वीर्यश्च वीरवीर्यौ इति भवति। तत्र आद्युदात्तं द्व्यच्छन्दसि इत्यतः छन्दसि इत्यनुवर्तते, किञ्च सोर्मनसि अलोमोषसि इत्यतः सोः इत्यनुवर्तते। उत्तरपदादिः इति अधिकारः अत्र सम्पद्यते एव। बहुव्रीहौ विश्वंसंज्ञायाम् इत्यतः बहुव्रीहौ इति लभ्यते। आदुर्दात्तः इत्यतः उदात्तः इति च अनुवर्तते। तत्र मूले सूत्रार्थः उक्तः वर्तते एवं सोः परौ बहुव्रीहौ छन्दस्याद्युदात्तौ, एवं खलु। तत्र नाम कौ वीरवीर्यौ इति भावः शेषपूर्णेन सूत्रार्थः उक्तः वर्तते। समीचीनं। व्याख्याता किं कथयति इति पश्यामः। वीरविक्रान्तौ चुरादिस्तत्र पचाद्यचि वीरः अचो यत् वीरेषु साधुरिति वा यत् वीर्यः उभयोः रूपसिद्धिः सा दर्शिता। तर्हि वीर इत्यत्र चिदन्तता भवति, अतः चितः इति स्वरः द्रष्टव्यः। वीर्यः इत्यत्र तिदन्तता भवति इति कृत्वा तित् स्वरः तत्र द्रष्टव्यः। चितः क्रमशः चितः तित्स्वरितम् इति आभ्याम् इति भावः। सम्यक्। तर्हि तदिदं मूलेपि उक्तं वर्तते, तद् यथाक्रमम् आगमिष्यति, पश्यामः। उदाहरणं पश्यामः। सुवीरेण रैण इत्यस्ति। सुवीरेण इत्यत्र अस्ति विचारः। सुशोभना शोभनः वीराः यस्य शोभनार्थे सु इति प्रयुज्यते। सुवीरेण तृतीयाविभक्तेः एकवचनान्तं भवति। सु इत्येतस्मात् परतः वीरशब्दः अस्ति एव, एवं खलु। अतः वीरवीर्यौ च इत्यनेन वीर इति शब्दस्य आद्युदात्तता भवति। चितः इति अन्तोदात्तता यद्यपि तस्य अस्ति, अतः प्रकृते सुवीरेण इत्यत्र वकारात् परतः ईकारः उदात्तः, ततः अनुदात्तं पदमेकवर्जमित्यनेन शेषनिघातः, ततः नाम प्रकृते तत्र उदात्तादनुदात्तस्य स्वरितः इति च विधानम् अवगन्तव्यम्। सम्यक्। अन्यथा पूर्वपदप्रकृतिस्वरत्वं भवति स्म इति भावः। अथवा अन्योपि विशेषः द्रष्टव्यः, अग्रे चर्च्येत। सुवीर्यस्य गोमतः इत्यस्ति अग्रिमम् उदाहरणं। सुवीर्य, अत्रापि वीर्य इत्येतस्य आद्युदात्तता भवति, ततः शेषनिघातः अनुदात्तं पदमेकवर्जं, ततः उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानं च भवति। अग्रे उच्यते
वीर्यशब्दः यत् प्रत्ययान्तः तत्र यतो नावः इत्याद्युदात्तत्वं नेति वीर्यग्रहणज्ञापकम्। तस्य सूत्रार्थः अस्माभिः दृष्टः खलु पूर्वं। किं यत् प्रत्ययान्तस्य द्व्यचः आदिरुदात्तो नावं विना, एवं खलु। प्रकृतिं कथयति वीर्यशब्दः यत् प्रत्ययान्तः तत्र यतो नावः इति आद्युदात्तत्वं नेति वीर्यग्रहणं ज्ञापकम्। एवं खलु। यदि तेनैव प्रकृते आद्युदात्तता प्रकृते सिद्धः भवति स्म तर्हि प्रकृतसूत्रे वीर्येति ग्रहणं कुतः कर्तव्यम्? अतः प्रकृतसूत्रे वीर्यग्रहणमेव ज्ञापकं। यथा यतो नावः इति आद्युदात्तं न प्रकृतसूत्रेणैव आद्युदात्तता भवति इति भावः। तत्र हि सति पूर्वेणैव सिद्धं स्यात्। व्याख्याता कथयति कथं पुनः एतद् ज्ञापकमिति तत्र हि सति इति। नाम तदेव तेनैव, नाम यतो नावः इत्यनेनैव खलु सिद्धं स्यात् इति भावः। अतः प्रकृतसूत्रेणैव तत्र नाम तत्र उत्तरपदाद्युदात्तता वीर्यशब्दस्य अवगन्तव्या। तेन यतो नावः इत्यस्य वैयर्थ्यम् इति नास्ति, तस्य अन्यत्रापि अवसरः अस्ति एव इति भावः। परन्तु तेन यदि आद्युदात्तता प्रकृते स्यात् यतो नावः इत्यनेन यत् प्रत्ययान्तस्य द्व्यचः आद्युदात्तः नावं विना, तर्हि बहुव्रीहौ कदाचित् पूर्वपदप्रकृतिस्वरापत्तिः स्याद्वा इति द्रष्टव्यम्। प्रकृते तु तस्य अप्रवृत्तौ नाम पूर्वपद प्रकृतिस्वरस्य नाम प्रकृतसूत्रे वीर्यपाठसामर्थ्यात् अथवा सूत्रारम्भात् बहुव्रीहौ विशेषविधानोक्तत्वात् बहुव्रीहौ पूर्वं या व्यवस्था उक्ता सा व्यवस्था न प्रवर्तेत, अपि तु उत्तरपदाद्युदात्तता एव स्यात् इति चिन्तयामः। सम्यक् इति एतावान् विशेषः एतत् सूत्रगतो भवति। अधुना अग्रिमं सूत्रं वयं पठामः। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति कूलतीर इति। मूलसूत्रं भवति कूलतीरतूलमूलशालाक्षसमव्ययीभावे इति। अस्य सूत्रस्य पदच्छेदं पश्यामश्चेत् कूलतीरतूलमूलशालाक्षसमम् इति प्रथमाविभक्तेः एकवचनान्तम् इदं पदं भवति। अव्ययीभावे इति सप्तमी विभक्तेः एकवचनान्तं पदं भवति। उत्तरपदादिः इति अत्र लभ्यते। अपि च तत्र आदिरुदात्तः इत्यतः उदात्तः इति च लभ्यते। बहुव्रीहौ इत्येतस्य प्रसङ्गः सम्पन्नः। अधुना अव्ययीभावप्रसङ्गः अग्रे वर्तते। सम्यक्। सूत्रार्थः स्पष्टत्वान्नोक्तः। व्याख्याता तत्र एव सत्यं व्याख्यात्रा सूत्रार्थः उच्यमानः वर्तते। किं कथयति एतान्युत्तरपदानि आद्युदात्तानि स्युः अव्ययीभावे कति सन्ति इति चेत् कूल तीर तूल मूल शाल अक्ष सम 7 वर्तन्ते। तत्र उपकूलम् एवं खलु उपकृष्णम् इतिवत् अव्ययीभावः अव्ययविभक्तिसमीपसमृद्धिवृद्ध्यर्था इत्यादि सूत्रद्वारा अव्ययीभावो भवति इति वयं जानीमः। अतः कूल इत्यत्र विद्यमानः यः ऊकारः तस्य उदात्तता प्रकृतसूत्रेण भवति। अपि च अनुदात्तं पदमेकवर्जम् इति शेषनिघातः उदात्तादनुदात्तस्य स्वरितः इति स्वरितविधानं च अत्र यथायथम् अवगन्तव्यं। ततः उपतीरम् अत्र तीरशब्दः परतः वर्तते। तत्र ती इति उपतूलम् इत्यत्र तूल इत्येतस्य तू इति उपमूलम् इत्यत्र मू इत्यस्य मू इति उपशालम् इत्यत्र शा इत्यस्य आ इति उपाक्षम् इत्यत्र अक्ष इत्यस्य अ इति सुषमं श इत्यत्र विद्यमानः अ इति निःशमं श इत्यत्र विद्यमानः नाम सम इत्यस्य उदाहरणमस्ति। एतत् षत्वं तत्र वहति विद्यमानः अ इति। एवं खलु
एतेषां सर्वेषामपि नाम ये स्वराः मया ये अचः मया अधुना परिगणिताः, एतेषां सर्वेषामपि उदात्तता भवति। नाम प्रकृतसूत्रेण आद्युदात्तता भवति, ततः अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः भवति, ततः तत्र स्वरितात् संहिता क्षन्तव्यः, उदात्तात् अनुदात्तस्य स्वरितः इत्यपि यथायथं ज्ञेयम्। अग्रे कथयति, व्याख्याता कथयति, सुषमम् इत्यादौ सुविनिर्दुर्भ्यः सुपि सूतिसमाः इति षत्वं, तेन षत्वं भवति। तस्य असिद्धत्वात् समशब्द एव अयं, नाम समशब्दः तु सूत्रेण पठितः, सूत्रे तु सम एव पठितः, परन्तु सः तु असिद्धः भवति इति कृत्वा प्रकृते एतत् सूत्रदृष्टौ तु तत्र सम एव भवति, अतः स्वरविधानाय क्लेशो नास्ति। तिष्ठतु प्रभृतेष्वेते, व्याख्याता कथयति, तेन अव्ययीभावसंज्ञा इति कथयति। वस्तुतः सर्वेपि एते शब्दाः तिष्ठतु प्रभृतिगणे पठिताः इति तु नावश्यकं खलु, न वा? यतः उपकूलम् उपतीरम् इत्यादिषु तु सुखेन अव्ययं विभक्तिसमीपसमृद्धि इत्यादिना समासः सिद्ध्यति खलु, परन्तु कदाचित् एतदतिरिक्ताः अर्थाः यदि विवक्षिताः, एतदतिरिक्ताः नाम विभक्त्याद्यतिरिक्ताः अर्थाः यदि विवक्षिताः, तदा कदाचित् तिष्ठतु प्रभृतिगणे एते पठ्यमानाः स्युः ग्रन्थकारेण इति चिन्तयामि। यतः पठितेषु उदाहरणेषु कतिचन एव यदि तिष्ठतु प्रभृतिगणीयाः अभविष्यन् तर्हि तु निश्चयेन तत्र व्याख्याता तान् निर्दिश्य एव वदति स्म। परन्तु एते नाम एते सर्वेपि शब्दाः इति वा, अव्ययीभाव समासाः सर्वेपि अत्र ये परिगणिताः ते सर्वेपि तिष्ठतु प्रभृतीनि गणे एव अन्तर्भवन्ति इति अस्ति वा इति प्रायः सर्वात्मना न स्यात्। सुषमं निश्शमम् इति एतदुदाहरणद्वयं स्यात्, परन्तु तथा चेत् एते इति बहुवचनप्रयोगः न युज्येत इत्यपि अस्ति। अतः द्रष्टव्यं समन्वयनं तदेव, नाम कदाचित् विभक्त्यादिषु वर्तमानः अर्थात् व्यतिरिक्तः अर्थः अपि वेदे क्वचित् स्यात्, अतः तिष्ठतु प्रभृतिगणे एव एतेषाम् अन्तर्भावः युक्तः इति ग्रन्थकर्त्रा चिन्तितं स्यात् इति मम भाति। विशेषस्तु इतोपि अत्र द्रष्टव्यः। अग्रे कथयति, कूलादिग्रहणं किम् उपकुम्भं, कुम्भशब्दः कूलादिषु नास्ति इति कृत्वा प्रकृते पूर्वपद उत्तरपदाद्युदात्तता न भवति, अपि तु यथायथम् अत्र क्षन्तव्यः अव्ययीभावः अस्ति खलु, अतः समासस्य इति समासान्तोदात्तस्वर एव भवति इति भावः। अव्ययीभावे किं परमकूलं, परमं चैतत्कूलं च प्रकृते कर्मधारयः वर्तते, अव्ययीभावः नास्ति। यद्यपि कूलशब्दः परतः वर्तते तथापि आद्युदात्तता न भवति, यतः अयं विषयः कर्मधारयस्य न तु अव्ययीभावस्य इति भावः इति एतावान् विशेषः एतत् सूत्रगतः भवति। अग्रिमं सूत्रमधुना पठामः। सूत्रं प्रति व्याख्याता इङ्गितं करोति, कंसमन्थ। तत्र मूले सूत्रं भवति कंसमन्थशूर्पपाद्यकाण्डं द्विगौ इति अस्ति। सम्यक् प्रकृते पदपरिचयं यदि प्राप्नुमः तर्हि कंसमन्थशूर्पपाद्यकाण्डम् इति प्रथमाविभक्तेः एकवचनान्तं पदं भवति, द्विगौ इति सप्तमी विभक्तेः एकवचनान्तं पदं भवति। कंसमन्थशूर्पपाद्यकाण्ड एतेषां समाहारद्वन्द्वः भवति। उत्तरपदादिः इति अधिकारः आदुदात्तः इत्येतस्मात् उदात्तः इति च प्रकृते अनुवर्तते। तत्र व्याख्याता कथयति, एतान्युत्तरपदानि द्विगौ आद्युदात्तानि स्युः। द्विगुग्रहणसामर्थ्यात् अव्ययीभावप्रसङ्गः अत्र न सम्बध्यते। तर्हि एवम् एतान्युत्तरपदानि द्विगौ आद्युदात्तानि स्युः। तर्हि पश्यन्तु, द्विकंस, द्विमन्थ, द्विशूर्पः,
द्विपाय्यं द्विकाण्डम् इत्यत्र सर्वत्रापि नाम क्रमशः द्विकंस इत्यत्र कङ् इत्यत्र विद्यमानः अकारः, द्विमन्थ इत्यत्र म इत्यत्र विद्यमानः अकारः, द्विशूर्प इत्यत्र शू इत्यत्र विद्यमानः ऊकारः, द्विपाय्य इत्यत्र पा इत्यत्र विद्यमानः आकारः, द्विकाण्डम् इत्यत्र का इत्यत्र विद्यमानः आकारः च प्रकृते उदात्तः भवति। ततः नाम अनुदात्तं पदमेकवचनम् इत्यनेन शेषनिघातः भवति। ततः तत्र नाम उदात्तादनुदात्तस्य स्वरितः इति स्वरितविधानमपि प्रकृते भवति। सम्यक्। ततः व्याख्याता किं किं कथयति इत्यपि पश्यामः। द्विकंस द्वाभ्यां कंसाभ्यां क्रीत इति तद्धितार्थे समासः, नाम तद्धितार्थः द्विगुः अत्र वर्तते। एवं खलु। कंसाट्टिठन् इति टिठन् तस्य अध्यर्थपूर्व इति लुकु सर्वत्र वयं संख्यापूर्वत्वं पश्यामः, अतः द्विगुस्तु अस्ति एव। द्विमन्थाः इति नास्ति खलु, द्विमन्थः इति दृश्यते मूले। वानवः व्याख्याता कथयति द्विमन्थ इति वक्तव्यं वस्तुतः। अस्तु, तत्र अग्रे किं कथयति? आर्हाद् गोपुच्छसङ्ख्या परिमाणाठक् इत्यादिना ठक् शेषं पूर्ववत्, नाम तस्य लुक् भवति इति भावः। द्विमन्थ इत्यत्र इति एव तत्र भवति इति भावः। ततः द्विशूर्प इति शूर्पादयन्यतरस्याम् इति कथयति। एतेन ऐ इति प्रत्ययः भवति, ततः तस्यापि लुक् भवति। तद्धितेषु द्विपाय्यं पाय्यसान्नाय्य निकाय्यामानहविरनिवाससामिधेनेषु, सूत्रं पूर्वं पठितं खलु, इत्यादिना पाय्यशब्दः परिमाणवाची निपातितः तत्र प्राग् वहते ठकु इति, तस्य च लुक्। एवं खलु। इत्येव किल, अन्यथा ठकः श्रवणं तु उदाहरणे नास्ति। द्विकाण्डं व्याख्याता कथयति। द्वे काण्डे प्रमाणम् अस्य प्रमाणे द्वे सजति मात्र च प्रमाणे द्विगोर्नित्यमिति वार्तिकेन तस्य लुक् च भवति इति भावः। अतः अत्र कथं द्विगुसमासः भवति तदर्थं द्विगुसमाससम्बद्धः तद्धितप्रत्ययः अपि प्रत्युदाहरणं व्याख्यात्रा परिचायितः स्मारितः। सम्यक् इति इमानि उदाहरणानि। प्रत्युदाहरणम् अस्ति द्विगौ किं परमकंसः परमश्चासौ कंसश्च इति प्रकृते द्विगुसमासः नास्ति, परन्तु कर्मधारयः वर्तते इति कृत्वा उत्तरपदाद्युदात्तस्वरः न भवति, परन्तु समासस्य इति समासान्तोदात्तस्वरे एव भवति इति भावः। समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। ततः अग्रिमं सूत्रं पश्यामः। मूले सूत्रं दृश्यते तत्पुरुषे शालायां नपुंसके इति। तत्पुरुषे इति सप्तमी विभक्तेः एकवचनान्तं पदं भवति। शालायाम् इत्यपि सप्तमी विभक्तेः एकवचनान्तमेव पदं भवति। नपुंसके इति तु इत्यपि सप्तमी विभक्तेः एकवचनान्तमेव भवति। सर्वाणि पदानि सप्तम्यन्तानि। उत्तरपदादिः इति अत्र लभ्यते। सम्यक्। ततः सूत्रार्थः द्रष्टव्यः। मूले शालाशब्दान्ते तत्पुरुषे तादृशः तत्पुरुषसमासः अपेक्षितः यस्य चरमं पदम् अथवा उत्तरपदं यद् वर्तते तद् शाला इति स्यात्। तत्पुरुष नपुंसकलिङ्गे अपि च नपुंसकलिङ्गस्थं लिङ्गस्थः सः तत्पुरुषः स्यात्। उत्तरपदमाद्युदात्तम् उत्तरपदं यद् वर्तते तद् आद्युदात्तं भवति। ब्राह्मणशालं व्याख्याता कथयति। ब्राह्मणानां शाला इति वा विग्रहः तत्र द्रष्टव्यः, परन्तु नपुंसकलिङ्गत्वं भवति। कुतः भवति इति चेत् विभाषासेनासुराच्छाया शाला निशानाम् इति नपुंसकलिङ्गम् अतः भवति इति भावः। सम्यक्। तर्हि अत्र उत्तरपदाद्युदात्तता जाता इति कृत्वा शा इत्यत्र विद्यमानः आकारः सः उदात्तः, ततः
शेषनिघातः अनुदात्तं पदमेकवर्जं ततः उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानं च तत्र भवति इति भावः। सम्यक्। ततः पृच्छति तत्पुरुषे किं दृढशालं ब्राह्मणकुलम्। अत्र तु दृढशाला यस्य कुलस्य तत्कुलं ब्राह्मणकुलं नाम तत्पुरुषः नास्ति बहुव्रीहिः अस्ति इति कृत्वा प्रकृते तद् व्याख्याता कथयति बहुव्रीहेः अयं तत्र पूर्वपदप्रकृतिस्वर एव भवति पूर्वपदञ्च निष्ठान्तत्वात् अन्तोदात्तम् एवं खलु। अतः ब्राह्मण दृढः इत्यत्र निष्ठान्तः सः शब्दः अतः तत्र अन्तोदात्तः एव प्रकृत्या तिष्ठति ततः शेषनिघातः ततः तत्र उदात्तादनुदात्तस्य स्वरितः इति स्वरितात् संहितायाम् अनुदात्तानाम् इति एकश्रुतिः च यथायथम् अवगन्तव्या। ततः अग्रे पृच्छते शालायां किं ब्राह्मणसेनं तत्र विचारः क्रियमाणः अस्ति वा व्याख्यात्रा इति पश्यामः। अग्रिमं प्रत्युदाहरणं पश्चात् पश्यामः। ततः पूर्वं किञ्चित् कथयन् अस्ति तत् पश्यामः। ननु चात्र लक्षणप्रयोक्तपरिभाषयैव न भविष्यति इति चेत् सत्यं क्व न भविष्यति यद् अधुनैव प्रत्युदाहरणं विचारितं किं दृढशालम् इत्यत्र कथयति किल तत्पुरुषे किं दृढशालं ब्राह्मणकुलं तर्हि तत्र लक्षणप्रविदोक्तयोः प्रविदोक्तस्यैव ग्रहणम् एवं खलु इति परिभाषयैव न भविष्यति चेत् सत्यं कथयति उत्तरार्थम् आवश्यकं तत्पुरुषग्रहणम् इहैव क्रियते परिभाषा अनाश्रयणाय नाम परिभाषा तु तत्र अनित्या खलु लक्ष्यानुरोधेन प्रवर्तते तथापि प्रकृतिप्रवृत्तिः अस्ति तयैव परिभाषया प्रकृतिनिवृत्तिः भवति इति चेत् तथा न उत्तरार्थम् आवश्यकम् अत्र तत्पुरुषग्रहणं कृतं वर्तते इति भावः। अस्तु प्रायः सर्वोदाहरणविषये अपि उक्तवान् इति भाति। ततः किमुच्यते शालायां किं ब्राह्मणसेनं शालाशब्दः परतः नास्ति नपुंसकत्वमस्ति सर्वमस्ति परन्तु प्रकृते तन्नाम तत्र शालाशब्दपरकत्वं नास्ति इति कृत्वा उत्तरपदाद्युदात्तता न भवति परन्तु पूर्वपदप्रकृतिस्वरः एव बहुव्रीहौ प्रकृत्या पूर्वपदम् इति अवगन्तव्यं नपुंसके किं ब्राह्मणशाला एवं खलु ब्राह्मणानां शाला विभाषासेनासुरा छायाशालांशानाम् इत्यनेन सूत्रेण विकल्पेन खलु नपुंसकलिङ्गता क्रियते। अतः प्रकृतेपि नैव तत्पुरुषविषयः खलु सत्यं अतः ब्राह्मणानां शाला इत्यत्र समासान्तोदात्तस्वर एव भवति पूर्वमपि शालायां किं ब्राह्मणशालमित्यत्रापि समासान्तोदात्तस्वर एव भवति बहुव्रीहिः नास्ति अयं तु प्रसङ्गः तत्पुरुषस्य वर्तते इति भावः। सम्यक् इति एतावान् विशेषः एतत् सूत्रगतः भवति। अग्रिमं सूत्रमधुना पश्यामः। अग्रे सूत्रं दृश्यते कन्था च इति। कन्था इति प्रथमाविभक्तेः एकवचनान्तं पदं भवति। च इति अव्ययपदं भवति। तत्पुरुषे शालायां नपुंसके इत्यतः तत्पुरुषे इति अनुवर्तते नपुंसके इति च अनुवर्तते। उत्तरपदादिः इति अधिकारः अत्र सम्बध्यते उदात्तः नाम आदिरुदात्तः इत्यतः उदात्तः इति च अनुवर्तते। सूत्रार्थः मूले उक्तः वर्तते तत्पुरुषे नपुंसकलिङ्गे तत्पुरुषः अपेक्षितः नपुंसकलिङ्गस्थः अपेक्षितः तत्पुरुषे इत्येतस्य अनुवर्तनं तत्पुरुषे शालायां नपुंसके इत्येतस्य इत्येतस्मात् ग्राह्यम् इत्युक्तमेव किल। अस्तु किमुच्यते तत्पुरुषे नपुंसकलिङ्गे नपुंसकलिङ्गस्थः तत्पुरुषः अपेक्षितः कन्थाशब्दः उत्तरपदम् आद्युदात्तं नाम कन्थाशब्दः उत्तरपदभूतः यः भवति तस्य आद्युदात्तता भवति इति भावः। सम्यक् सौषमिकन्थम् आह्वरकन्थम् इति उदाहरणद्वयं वर्तते। व्याख्याता कथयति सौषमिकन्थं शोभनः शमः अस्य सुषमः
तस्यापत्यं सौषमिः एवं खलु। अत इयति इदन्तत्वात् अथवा बाह्वादित्वात् वा इयत्र द्रष्टव्यः। तस्य कन्था सौषमिकन्थं संज्ञायां कन्थोशीनरेषु इति नपुंसकत्वम् आह्वरकन्थम् आङ् पूर्वात् ह्वयतेः आतश्चोपसर्गेति कः एवं खलु। आङ् पूर्वकत्वात् ह्वयतेः तत्र प्रयोगः अस्ति आह्वरकन्थम्। वस्तुतः एवं व्युत्पत्त्या तु आह्व इत्येव सिद्ध्यति, आह्वर इति न सिद्ध्यति खलु। तथा चेत् हुरु कौटिल्ये इति धातुः ग्राह्यः। अतः व्याख्यातुः पूर्वतः अत्र आह्व इति कप्रत्ययान्तं पूर्वपदम् आह्वकन्थमिति उदाहरणं स्यात् इति चिन्तयामि। आह्वरकन्थमिति चेत् तर्हि तु हुरु कौटिल्यार्थकः अत्र धातुः ग्राह्यः। सम्यक् पाठभेदः भवितुम् अर्हति। तर्हि तेन किं, तेन प्रकृते नपुंसके कन्था च इत्यनेन उत्तरपदाद्युदात्तता भवति। उदाहरणद्वयेपि कन्थ इत्यत्र ककारात् परतः यः अकारः भवति सः अकारः उदात्तः भवति। ततः अनुदात्तं पदमेकवर्जमित्यनेन शेषनिघातः भवति। ततः उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानं च भवति इति भावः। सम्यक्। ततः अग्रे उच्यते नपुंसके किं दाक्षिकन्था इत्यस्ति। प्रकृते नपुंसकलिङ्गता नास्ति। संज्ञायां गन्थो शीनरेषु इत्यनेन अपि तत्र विकल्पेन नाम नपुंसकलिङ्गता विधीयते इति कृत्वा द्रष्टव्यं। विकल्पेन एव किल, विकल्पेन तु न क्रियते, परन्तु अत्र संज्ञा न स्यात्। संज्ञायामेव तत्र नपुंसकलिङ्गविषयः एवं खलु। अस्तु, आं तर्हि प्रकृते नपुंसकत्वं नास्ति इति कृत्वा तत्र उत्तरपदाद्युदात्तता न भवति, परन्तु समासस्येति अन्तोदात्ततैव अत्र अवगन्तव्या। सम्यक् इति अयम् एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रमधुना पठामः। मूले व्याख्यायाञ्च अग्रे सूत्रं दृश्यते आदिश्चिह्णादीनाम् इति। तत्र आदिः इति तत्र प्रथमाविभक्तेः एकवचनान्तं भवति। चिह्णादीनाम् इति षष्ठीविभक्तेः बहुवचनान्तं भवति। तत्र चिह्णः आदिः येषां ते चिह्णादयः, तेषां चिह्णादीनाम्। चिह्णः आदिः येषां इति विग्रहः उक्तः खलु। अतः अत्र गणः कश्चन वर्तते। चिह्ण, मधुर, मधुगुर, वैतुल, पटत्क, वैडालिकर्णक, वैडालिकर्णी, कुक्कुट, चिक्कण, चित्कण इति एते शब्दाः अत्र वर्तन्ते। प्रकृते कन्था च इत्यतः कन्था इत्यनुवर्तते। तत्पुरुषे शालायां नपुंसक इत्यतः तत्पुरुष इत्यनुवर्तते। नपुंसके इति अपि लभ्यते। उत्तरपदादिः इति अधिकारः अत्र सम्बध्यते। किञ्च आदिरुदात्तः इत्यतः उदात्तः इति च लभ्यते। सूत्रार्थः द्रष्टव्यः। मूले कन्थान्ते तत्पुरुषे नाम तत्पुरुषसमासः अपेक्षितः। कीदृशः अपेक्षितः? कन्थान्तः अपेक्षितः। नपुंसकलिङ्गे नपुंसकलिङ्गता च तस्य अपेक्षिता। चिह्णादीनाम् आदिरुदात्तः, चिह्णादिगणे पठिताः ये शब्दाः वर्तन्ते तेषाम् आदिरुदात्तता भवति इति भावः। चिह्णकन्थम् एवं खलु। तत्र उदाहरणद्वयमस्ति। चिह्णकन्थं, मन्दुरकन्थं। सम्यक् व्याख्याता कथयति चिनोतेः क्विप् चित् हन्तेः पचाद्यच् पचाद्यच् हनः चिहन् चिहण इति निपातनात् तलोपः क्व चिनोतेः चीत् नाम अत्र ह्रस्वस्य प्रतिकृति तुक् इति तुगागमः अपि भवति खलु। तलोपहणत्वञ्च। ततः मन्दुरकन्थनं
इति चिह्णशब्दस्य व्युत्पत्तिम् उक्तवान्। ततः मन्दुरकन्थनम् इत्यत्र इति एतद्विषये कथयति वा इति द्रष्टव्यं। मलमल्लधारणाभ्यां रः निपातनाल् लस्य दत्त्वम् एवं खलु। मन्दरः आदिः आदिरिति वर्तमानः इति पूर्वत्र ह्यादिग्रहणम् उत्तरपदादिसम्बद्धं। मन्दरः एकक्षणम् अत्र किञ्चित् पाठः दुष्टः। नाम आभ्यां रः निपातनालस्य दत्त्वं मन्दरः एतदनन्तरं पूर्णविरामः स्थापनीयः। तदनन्तरम् आदिरिति वर्तमानः इति पूर्वत्र ह्यादिग्रहणम् उत्तरपदाभिसम्बद्धम्। इह तु चिह्नादीनां पूर्वपदानाम् आद्युदात्तत्वम् इष्यते, तदर्थं पुनरादिग्रहणं कर्तव्यं। तद्मूले अपि उक्तमेव खलु। पश्यन्तु, नाम आदिरिति वर्तमाने, नाम आदिः इति अनुवृत्त्या लभ्यते एव खलु। कथयति पुनर्ग्रहणं, पुनः अत्र आदिग्रहणं यत् कृतं वर्तते पूर्वपदस्य आद्युदात्तार्थं। तर्हि प्रकृते पूर्वपदं यद् वर्तते, नाम चिह्ण मन्दुर इत्यादयः ये गणे पठिताः शब्दाः वर्तन्ते, तेषामेव आदिरुदात्तता भवति। तर्हि चि इत्यत्र विद्यमानः इकारः, मन्दुर इत्यत्र म इत्यत्र विद्यमानः अकारः च आद्युदात्ततां भजते। ततः तत्र अनुदात्तं पदमेकवर्जमिति शेषनिघातः उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानं च भवति। अतः अपि च तद् किं उदात्तादनुदात्तस्य स्वरित इत्यनेन स्वरितविधानं स्वरितात् संहितायाम् अनुदात्तानाम् इत्यनेन एकश्रुतिः च द्रष्टव्या। एवं खलु इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीम् अग्रिमं सूत्रं वयं पठामः। व्याख्याता अग्रिमसूत्रस्य उदाहरणे चर्चां करोति। वयं तावत् समग्रं सूत्रं पश्यामः। चेलखेटकटुककाण्डङ्गर्हायाम् इत्यस्ति सूत्रं। चेलखेटकटुककाण्डम् इति प्रथमाविभक्तेः एकवचनान्तं भवति। गर्हायाम् इति सप्तमी विभक्तेः एकवचनान्तं भवति। तत्र चेलश्च खेटश्च कटुकश्च काण्डञ्च चेलखेटकटुककाण्डं समाहारद्वन्द्वः अवगन्तव्यः। तत्र तत्पुरुषे शालायां नपुंसके इत्येतस्मात् सूत्रात् तत्र तत्पुरुषे इत्यनुवर्तते। सम्यक्। किञ्च उत्तरपदादिः इति अधिकारः अस्ति एव। उदात्तः आदिरुदात्तः इत्यतः उदात्तः इति च अनुवर्तते। सूत्रार्थः द्रष्टव्यः। चेलादीन्युत्तरपदान्याद्युदात्तानि गर्हायां गम्यमानायां, नाम निन्दायां गम्यमानायाम् इति भावः। पुत्रचेलं खलु। चेलं वस्त्रं तद्वत् तुच्छमित्यर्थः। नाम पुत्रस्य चेलम् इति वा विग्रहः तत्पुरुषसमासस्थः कर्तुं शक्यः। पुत्रश्चेल इव इति वा विग्रहः अत्र कर्तुं शक्यः। अतः पुत्रचेल इति तत्र सिद्ध्यति। तर्हि प्रकृते नाम अत्र गर्हः जायमानः अस्ति। नाम पुत्रः चेल इव इति यदि उच्यते तर्हि यथा चेलं नाम वस्त्रं यथा प्रयुज्यते तद्वत् पुत्रस्य मूर्खस्य पुत्रस्य अधर्मिणः अधर्मगामिनः वा पुत्रस्य तथा अपेक्षा यथापेक्षम् उपयोगः क्रियते इति। नाम केनचन प्रकारेण तत्र गर्हः निन्दा गम्यमाना भवति। तदा एव तत्र उत्तरपदाद्युदात्तता अत्र अवगन्तव्या। एवमेव अन्यानि उदाहरणानि अपि पश्यामः। नगरखेटं दधिकटुकं प्रजाकाण्डं एवं खलु इति कटुककाण्डं ग्रह एवमेव। तर्हि अत्र क्रमशः सर्वेषु उदाहरणेषु पुत्रचेलम् इत्यत्र चे इत्यस्य एकारः, नगरखेटम् इत्यत्र खे इत्यस्य एकारः, दधिकटुकम् इत्यत्र क इत्यस्य अकारः, प्रजाकाण्डम् इत्यत्र का इत्येतस्य च आकारः क्रमशः तत्र उदात्तः भवति। ततः अनुदात्तं पदमेकवर्जमित्यनेन शेषनिघातः उदात्तादनुदात्तस्य स्वरितः इति स्वरितविधानं च अत्र अवगन्तव्यं। सम्यक्। व्याख्याता कथयति चेलं वस्त्रं तद्वत् तुच्छमित्यर्थः। अस्तु, कः सः पुत्रः इति भावः। नगरखेटं खेटं तृणनाम तद्वत् दुर्लभं तद्वत् दुर्बलं नगरं
नगरं खेटमिव इति वा वक्तुं शक्यते। दधिकटुकं कटुगतस्वादु तद्वत् गतस्वादु। किं दधिकटुकं नाम विग्रहः प्रदर्शितः खलु, नाम कटुगतस्वादु तद्वत् गतस्वादु। नाम दधिः अस्ति परन्तु एतत् सम्यक् नास्ति, अस्मिन् स्वादः एव नास्ति इति निन्दा वर्तते तत्र। प्रजाकाण्डमिति काण्डमिति शरनाम स यथा पीडाकरः एवं भूतम्। अस्तु, प्रजाकाण्डम् इत्यतः आदाय अग्रिमपाठे विचारं कुर्मः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहरदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम्। एवञ्च अस्माकं क्रमे समासस्वरप्रकरणस्यास्य अयं 17 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।